अथैतदप्य शक्तोऽसि कर्तुम् मध्योगमासितः सर्वकर्मफल त्यागात् ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यास ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफल त्यागात् शान्ति अनन्तरम् अतेष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहङ्कार समदुःख सुखक्रमे सन्तुष्टः सतत योगी तथा निश्चय मया पीडितं मनोबुद्धि यः भक्तः सः मे प्रिय यस्मात् न उद्विजते लोको लोकात् न उद्विजते जय हर्षामर्षभयो मुक्तो यः स च मे प्रिय अल्पेक्ष शुचिदक्ष उदासीन गत यथ सर्वारंभ परित्याग यः भक्तः सः मे प्रिय यो न हस्यति न दृष्टि न काक्षति न शोचति शुभाशुभ परित्यागे भक्तिमान् यः स च मे प्रिय समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंग विवर्जिता तुल्य निंदा स्तुति मौनि संतुष्ट येन केनचित् अनिकेत स्थिर मुक्ति भक्तिमान् मे प्रिय ये तु धर्मामृत्यमिदं यथोक्तं पर्युपासते श्रद्धानामत् परमा भक्ता ते अतीव मे प्रिय।